उच्छिष्टगणेशकवचम्। अथ श्री उच्छिष्टगणेशकवचं प्रारम्भः। देवी उवाच देवदेव जगन्नाथ सृष्टिस्थितिलयात्मक विना ध्यानं विना मन्त्रं विना होमं विना जपं येन स्मरणमात्रेण लभ्यते चाशु चिन्तितं तदेव श्रोतुमिच्छामि कथयस्य जगत्प्रभो। ईश्वर उवाच शृणुदेवी प्रवक्ष्यामि गुह्यात् गुह्यतरं महत् उच्छिष्टगणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धितम् एकान्ते निर्जनेरन्ये गह्नवे च रणाङ्गने सिन्धुतीरे च गङ्गायाः कुले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यक् जपं चरेत्। स्नानशौचादिकं नास्ति निर्वधनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये। सहस्रशपथं कृत्वा यदि स्नेहोऽस्ति मां प्रति निन्दकाय कुशिष्याय कलाय कुटिलाय च दुष्टाय परिशिष्याय घातकाय शटाय च वञ्चकाय वरज्ञाय ब्राह्मणी गमनाय च अशक्ताय च क्रूराय गुरुद्रोहराय च न दातव्यं न दातव्यं न दातव्यं कदाचन गुरुभक्ताय दातव्यं सच्चिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्रेण अन्यथा न च सिद्ध्यति। गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदं देहोच्छिष्टैः प्रजपत्यं ततोच्छिष्टैर्महामनुः आकाशे च फलं प्राप्तं नान्यथा वचनं मम एषा राजवती विद्या विना पुण्यं न लभ्यते। अथ वक्ष्यामि देवेशि कवचं मन्त्रपूर्वकं येन विज्ञातमात्रेण राजभोगफलप्रदं। ऋषिर्मे गणकः पातु शिरसि च निरन्तरं त्राहि मां देवी गायत्री छन्दो ऋषिः सदा मुखे हृदये पातु मां नित्यमुच्छिष्टगणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा पाश्चद्वये सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भूमध्ये तारबीजकं हरिस्त्वक्तश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु कर्णो पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतीश्वरः परः पातु अस्यां जिह्नां स्वयं वपुः तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गम्बीजं च तथा रक्षेत् तथा त्वग्रे च पुस्तके सर्वकामश्च पातु मां च करद्वये उच्छिष्टाय च हृदये वह्निबीजं ततोदरे मायाबीजं तथा कट्यां द्वावुरु सिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसः पादपर्यन्तमुच्छिष्टगणनायकः आपादमस्तकान्तं च उपापुत्रश्च पातु मां दिशोष्टौ च तथाकाशे पाताले विदिशाष्टके अहर्निशं च मां पातु मदचञ्चललोचनः जले नले च संग्रामे दुष्टकारागृहे वने राजद्वारे घोरपते पातु मां गणनायकः इदं तु कवचं गुह्यं मम वक्त्राद्विनिर्गतं त्रैलोक्ये सततं पातु द्विभुजश्च चतुर्भुजः ब्राह्ममभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः सर्वसिद्धिप्रदं देवी कवचमृद्धिसिद्धिदम् एकान्ते प्रजपेन्मत्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचमुच्छिष्ट गणनायकं सर्ववर्मसु देवेशि इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणां शिवपुत्रः सदा पातु मां सुरार्चितः गजाननः सदा पातु गणराजश्च पातु मां सदा शक्तिरतः पातु मां कामविघ्नः सर्वाभरणभूषाढ्यः पातु मां सिन्दूरार्चितः पंचमोदकरः पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु मां च धनेश्वरः गदाधरः सदा पातु मां काममोहितः नग्रनारीरतः पातु मां च गणेश्वरः अक्षयं वरदः पातु शक्तियुक्तिः सदावतु बालचन्द्रः सदा पातु नानारत्नविभूषितः उच्छिष्टगणनाथश्च मदागुणितलोचनः नारीयो निरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु मां भगवल्लभः जटाधरः सदा पातु मां च किरीटकः पद्मासनास्थितः पातु रक्तवर्णश्च पातु मां नग्रसाममदोन्मत्तः पातु मां गणदैवतः वामाङ्गे सुन्दरीयुक्तः पातु मां मन्मथ प्रभुः क्षेत्रपः पिशितुं पातु मां श्रुतिपाठकः
भूषणाढ्यस्तु मां पातु नानाभोगसमन्वितः स्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरक्तचन्दनमयः सुलक्षणगणेश्वरः श्वेतार्कगणातश्च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः प्रवालकगणाध्यक्षो गजदन्तो गणेश्वरः हरिबीजगणेशश्च भद्राक्षगणनायकः दिव्यौषधि समुद्भूतो गणेशाश्चित्तप्रदः लवणस्य गणाध्यक्षो मृत्तिकागणनायकः तण्डुलाक्षगणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकाक्षगणाध्यक्षो रुद्राक्षगणदैवतः नवरत्नगणेशश्च आदिदेवो गणेश्वरः पञ्चानन चतुर्भक्तः षडाननगणेश्वरः मयूरवाहन पातु पातु मां मूषकासनः पातु मां देवदेवेशः पातु मां ऋषिपूजितः पातु मां सर्वदा पातु मां देवदेवेशः पातु मां ऋषिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुः प्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु भूमिस्थं च सदा पातु पातालस्थं च पातु माम् अन्तरिक्षे सदा पातु आकाशस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु मां बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनं राजद्वारस्थितं पातु पातु मां शीघ्रसिद्धितः भवानी पूजितः पातु ब्रह्मा विष्णुचिवार्चितः इदं तु कवचं देवी पठनात् स सर्वसिद्धिदम् उच्छिष्टगणनाथस्य समन्त्रं कवचं परं स्मरणात् भूतिपतित्वं च लभते साङ्गतां ध्रुवं स्मरणात् भूभुजत्वं वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणं प्रातर्मध्याह्नसाज्ञाह्ने दिवारात्रौ पठे नरः चतुर्थ्यां दिवसे रात्रौ पूजने मानदायकं सर्वसौभाग्यदं शीघ्रं दारिद्र्यार्णवघातकं सुधार सुप्रजा सौख्यं सर्वसिद्धिकरं नृणां जले तवानलेरण्ये सिन्धुतीरे सरितटे श्मशाने दूरदूषे च रणे पर्वतगह्नरे राजद्वारे भये घोरे निर्भयो जयते ध्रुवं सागरे च महाशीते दुर्भिक्षे दुष्टसङ्कटे भूतप्रेतपिशाचादि यक्षर राक्षसजे भये राक्षसी यक्षिणी क्रूरा शाकिनी डाकिनी गणाः राजमृत्युहरं देवी कवचं कामधेनुवत् अनन्तफलदं देवी सति मोक्षं च पार्वती कवचेन विना मन्त्रं यो जपेत् गणनायकम् इह जन्मानि पापिष्टो जन्मान्ते मूषको भवेत् इति परमरहस्यं देवदेवार्चनं च कवचपरमदिव्यं पार्वतीपुत्ररूपं पठति परमभोगैश्वर्यमोक्षप्रदं च लभति सकलसौख्यं शक्तिपुत्रप्रसादात् इति परमरहस्यं देवदेवार्चितस्य कवचमुदितमेतत् पार्वतीशेन देव्यै पठति स लभ्यते वैभिक्तितो भक्तवर्यः प्रचुरसकलसौख्यं शक्तिपुत्रप्रसादात् इति श्रीरुद्रयामलमन्त्रे उमामहेश्वरसंवादे श्रीमद् उच्छिष्टगणेशकवचं समाप्तम्।